नमस्ते प्रिय प्रेक्षकाः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। विमानात् अधिकं वेगेन सञ्चरतां हैपर्लूप् रेल्यानानाम् अद्भुतसृष्ट्यः भारतराष्ट्रे अपि आगन्तुं चिरकालं न आवश्यकं भवति इति वैद्युतवाहननिर्माण मेखला उपदेशकः श्री मदन मोहन प्रस्तौति स्म। द इन्स्टिट्यूशन ऑफ इंजीनियर इंडिया इति संघेन रेल्याने विषये कृतायां चर्चायाम् एव हैपर्लूप् रेल्यानानाम् आशयः भारतराष्ट्रे अपि स्थापितुं समयः आगतः इति सः प्रस्तावयति स्म। हैपर्लूप् रेल्यानानां निर्णयार्थं मद्रास् IIT संघेन साकं कृतानि गवेषणानि पुरोगच्छति। यदि याथार्थ्यं भविष्यति चेत् प्रतिहोरां 1000 किलोमीटर् वेगेन रेल्यानानि सञ्चरितुं शक्यन्ते च। रेल् मार्गाणि रेल् चक्राणि च विना एव भूमिम् अस्पृशन् भूनालिकाद्वारा एव अतिवेगेन सञ्चरितुं शक्यते इत्येव हैपर्लूप् रेल्यानानां सविशेषताः। हैपर्लूप् पद्धत्याः विशेषता कान्तिकशक्त्या तथा कंप्रेसर् साहाय्येन च प्रवर्तमाना पद्धतिः भवति। अधुना चैना जर्मन् राष्ट्रयोः प्राबल्ये स्तः। ऑनलाइन चीटिंग व्यवहारविषये चलचित्रतारं श्री जयसूर्यं विरुद्ध्य कर्शन निर्णयं कृत्वा एन्फोर्स्मेंट डायरेक्टरेट अथवा ED संघः 1.4 ലക്ഷം മൂല്യയുക്താनि स्थावरजंगम वस्तूनि ED संघः निगृह्णाति स्म। सेव् बॉक्स इति ऑनलाइन संघस्य फ्रांचैसी वाग्दानं कृत्वा केरलीयः संघाटकः त्रिशूर् देशीयः सादिक रहमान इति युवा सर्वकारस्य अनुमतिं विना कोटिशः रूप्यकाणि सम्पाद्य जनान् वञ्चितः आसीत्। अस्य संघस्य पदोन्नति प्रवर्तनरूपेण श्री जयसूर्यः 1 कोटि रूप्यकाणि प्रतिफलं सम्पादितवान् इति च ED संघेन दृष्टः अस्ति। अस्मिन् व्यवहारे च द्विवारं ED संघः जयसूर्यम् आहूय प्रश्नं कृतवान् च। तुच्छमूल्ये इलेक्ट्रोनिक् सामग्रीणि ऑनलाइन द्वारा वाग्दानं कृत्वा एव सः जनानां विश्वासं समार्जयत्। अस्य निदानं च उत्तेजकस्य जयसूर्यस्य वाचः इति ED संघेन दृष्टः अस्ति। धन्यवादः।